श्रीमद्भागवतं पञ्चमस्कन्धः अथ दशमोऽध्यायः 12 श्लोकम्। विशेषबुद्धिर्विवरं मनाक् च पश्यामयन् व्यवहारदोऽन्यत् क ईश्वरस्तत्र किमीशतव्यं तथाभिराजन् करवाम किं ते उन्मत्तमद्द जडवत्स्व संस्थां गदस्य मे वीरचिकित्सितेन अर्थकियान् भवता शिक्षितेन स्तब्ध प्रमत्तस्य च पिष्टभेषग शिशुवाच एतावद अनुवाद परिभाषया प्रत्युदीर्य मुनिवर उपशमशील उपरधानात्म्य निमित्त उपभोगेन कर्मारब्धं व्यपनयन् राजयानमपि ततो भाग स चापि पाण्डवेय शिन्दशौवीरपदि तत्त्वजिज्ञासायां सम्यक् सत्तयादि कृतादि हारस्तत्कृत यग्रन्थिमोचनं द्विजवच आश्रित्य बहुयोग ग्रन्थसम्मतं त्वरयावरुह्य शिरसा पादमूलम् उपसृतः क्षमाभयन् विगतनृपतेवस्मयमुवाच कस्त्वं निगूढशरसि द्विजानां विवर्षशूद्रं कदमो अवधूतः कश्यासि कुत्रत्यैहापि कस्मात् क्षेमाय नश्चेदसि नोदशुक्लः नागं विशङ्के सुरराजवज्रा न त्रियक्षशूलन्न यमस्य दण्डात् नाग्नि अर्घसोमानिल वित्तपास्त्रा सङ्गे भृशं ब्रह्मकुलावमानात् तद्ब्रूहि यशङ्गो जडवन्निगूढ विज्ञानवीर्यो विचरस्य पारग वचांसि योगग्रदिता निषादो न क्षमन्ते मनसा बिभेतुम् अहं च योगेश्वरमात्मतत्त्व विदामुनीना परमं गुरुं वै भ्रष्टं प्रवृत्तहिमि कारणं तत् साक्षातरिं ज्ञानकलावतीर्णम् स वै भवान् लोकनिरीक्षणार्थम् अव्यक्तलिङ्गो विचरत्यपिष्पीत् योगेश्वराणां गतिमन्दबुद्धिः कथं विचक्षेद गृहानुबन्धः पृष्ठश्रम कर्मद आत्मनो वै वर्धुर्गन्धुर्भवतश्चानुमन्ये यदा सदोधा नयनान्यभावात् चमूलयिष्टो व्यवहारमार्गः स्थाल्यग्निताभात् वयशोभिताभस्तत्तापदस्तण्डुलगर्भरन्तिः देहेन्द्रियाश्वास यसन्ये निकर्षात् तस्मिन् संस्कृते पुरुषस्यानुरोधात् शास्ताभिगोप्ता नृपति प्रजानां यत्किङ्करो वै न पिनष्टिभिष्टं स्वधर्ममाराधनम् अच्युतस्य यदीकमानो विजहात्यगौकं तन्मे भवान् नरदेवाभिमान अदेन दुश्चीकृत कृतशत्तमस्य प्रचिष्टमैत्री त्रिदशमार्धबन्धो यदादरे शतपति आनमं गग स विक्रिया विश्वसुकृतशकस्य साम्येन विधापि पदेस्तवापि महद्विमाना सुकृतातिमात्रं नक्ष्यत्यतूराद् अभिक्षूलपानिके इति श्रीमद्भागवतमहापुराणे पञ्चमस्कन्धे दशमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।